प्रचारं कृत्वा सम्भाषणं कारयित्वा ते मन्दं सा भाषा तत्रत्य राष्ट्रभाषा जाता। सो एकां भाषा पुनरानेतुम् एवं बहु कष्टं किमपि नास्ति, तदर्थं श्रमः अपेक्षितः। तर्हि भाषायाः सरलमुखं स्वीकृत्य एतत् सुसाध्यम् इति मनसि विचिन्त्य वयं समाजं प्रति गच्छामः। एवं बहु कष्टं दुष्करं किमपि तत्र नास्ति। तस्य उदाहरणाय वदामि, भारते अपि केचन ग्रामाः इदानीं संस्कृतग्रामाः इति प्रसिद्धाः सन्ति। यदा कर्णाटकराज्ये मथुर् इति अस्ति, मध्यप्रदेशं गच्छामः चेत् जिरि इति ग्रामः अस्ति। इदानीमपि जबल्पूर् पार्श्वे कश्चन ग्रामः गतवान् आसम्। तत्रापि एव संस्कृतसम्भाषणप्रचारम् एतद्द्वारा तत्र ग्रामे सर्वे ग्रामवासिनः संस्कृतेन व्यवहारं कुर्युः इति भावना भवति तत्र। तर्हि एतत् कथं साध्यं भवति? एकः ग्रामः, एकः प्रदेशः, तत्रत्य सहस्रशः जनाः ते एतया भाषया भाषणं कर्तुं सामर्थ्यं सम्पादयन्ति इत्युक्ते सर्वेपि सामर्थ्यं सम्पादयितुं शक्नुवन्ति। अनन्तरं सर्वेपि सामर्थ्यं सम्पादयन्ति इति न। भवन्तः जानन्ति वा, 20% जनाः भारते इंग्लिश माध्यमेन वक्तुं न जानन्ति। अत्यधिकं 10% भवति इंग्लिश भाषया व्यवहारं कर्तुं जानन्ति। परन्तु इंग्लिश भाषायाः प्रभावः भारते कियदस्ति? कियत् प्रतिशतजनाः वक्तुं शक्नुवन्ति? अत्यधिकं 10% जनाः वक्तुं शक्नुवन्ति। नगरे ये जीवन्ति ते, भारतस्य अधिकभागः ग्रामेषु भवन्ति। ते तु ABCD अपि न जानन्ति। तर्हि 10% जानन्ति, परन्तु महान् प्रभावः। तर्हि अस्मिन् राष्ट्रे वयं जीवामः। अस्माकं सर्वाः अपि प्रादेशिकभाषाः संस्कृतमूलाः। सर्वाः अपि प्रादेशिकभाषाः संस्कृतमूलाः। कुत्रचित् दक्षिणप्रदेशेषु जनाः कथयन्ति तथा न इति, तथा किमपि न। भवन्तः किञ्चित् न्यूनम् अधिकम् इति भवति। यदा अहं मलयाळभाषी अस्मि, मम मातृभाषा मलयाळभाषा अस्ति। मलयाळभाषायां मोर् देन् 85%, नियर् अबौट् 90% शब्दाः संस्कृतशब्दाः। तर्हि एषा भाषा, पश्यतु, एषा भाषा संस्कृतभाषा इति अस्माकं जीवने प्रादेशिकभाषाद्वारा अस्माकं मुखे अस्ति। इंग्लिश भाषा वस्तुतः वयं कदापि न ज्ञातवन्तः, कदापि न श्रुतवन्तः। तस्य कोऽपि शब्दः अस्माकं प्रादेशिकभाषासु न। तथापि एते लघुबालकाः विद्यालयं गत्वा नर्सरी क्लास्तः आरभ्य आङ्ग्लं वक्तुं सामर्थ्यं सम्पादयन्ति चेत् अस्माकं प्रादेशिकभाषायां 90% शब्दाः यस्याः भाषायाः भवन्ति, तां भाषां वयं व्यवहारे आनयितुं का कष्टता भवति? कापि नूतना भाषा इंग्लिश, तत्रत्य एकोऽपि शब्दः अस्माकं व्यावहारिक प्रादेशिकभाषायाः शब्दः न, एकोऽपि शब्दः नास्ति। तां भाषां वयं पठामः। तर्हि अत्र मोर् देन् 60%, 70%, 80% शब्दाः वयं प्रादेशिकभाषायां वयं प्रयोगं कुर्मः। तादृशी भाषां व्यवहारे आनेतुं दुस्साध्यमिति न, दुस्साध्यमिति न, सुसाध्यमस्ति इति मम कथनस्य आशयः। सुसाध्यमस्ति, परन्तु तदर्थं श्रमः करणीयः। तर्हि एषा भाषा सरला, सा सरला भाषा अस्माकं नित्यजीवने अस्ति एव, नित्यव्यवहारे अस्ति। प्रतिदिनं वयं प्रादेशिकभाषया भाषां वार्तालापं कुर्मः। तत्र मोर् देन् 70% अथवा 80% शब्दाः ते एव शब्दाः, तत्र केवलं तस्य उपसर्गः अनन्तरं प्रत्ययः तत्र योजनं भवति। यदा एकत्र रामन् इति कथयति चेत् वयं रामः इति कथनीयं, तावदेव अस्ति। तर्हि एवं किञ्चित् प्रयत्नेन तद् कर्तुं शक्नुमः। तद् हिब्रू भाषाविषये उक्तवान्। भारते इदानीं संस्कृतग्रामाः इति विषये अस्ति। प्रादेशिकभाषाव्यवहारे संस्कृतशब्दानां
महत्त्वं प्रभुत्वम् इति अस्ति। एतत् सर्वम् अस्माकं सूचकमस्ति, एतत् साध्यमस्ति। सो दिस् इस् सिम्पल्। अनन्तरम् एतत् साध्यमस्ति। अनन्तरम् एतत् कालघण्टस्य आवश्यकता अस्ति। इदानीं कालः, इदानीं भारतस्य अत्यन्तविकासस्य कालः एषः। भारतं विश्वगुरुत्वं प्रति वयं गच्छामः। सो अस्माकं टार्गेट् अस्ति इदानीं 2047 इति अस्माकं विकसितभारतम् इति अस्माकं कन्सेप्ट् अस्ति। सो विकसितभारतम् इत्युक्ते भारतं ज्ञानस्य केन्द्रं भवेत्। विकसितभारतम् इति इतोपि अस्माकं सर्वेषु गृहेषु AC स्थापयन्ति, इतोपि एक टीवी अस्ति चेत् 5 टीवी स्थापयन्ति इति विकसितभारतं न। अस्माकं GDP वर्धेत, अस्माकं ग्रोत् रेट् वर्धेत, विश्वम् अस्मान् पश्येत्। अर्थात् नेतृत्वं, विकसितभारतम् इत्यस्य आशयः जगतः नेतृत्वम् अस्माकं हस्ते भवेत्। सो जगतः नेतृत्वस्य आधारः किं भवेत्? जगतः नेतृत्वस्य आधारः ज्ञानं भवेत्। ज्ञानम् इति लीड् करोति अग्रे, बलं न अथवा फोर्स् न। एककालखण्डः एवम् आसीत्, सेना, युद्धम् इत्यादिकं बलं। इदानीं तथा नास्ति। इदानीं ज्ञानबलं, सेनाबलं न। सेनाबलम् इस् रिप्लेसिङ्ग् बै ज्ञानबलं, नालेड्ज् इकानमी इति भवति। सो भवन्तः जानन्तु, ज्ञानम् इति भारतस्य ज्ञानम् इति कुत्र अस्ति? भारतस्य ज्ञानम् इति मूलज्ञानम् इति संस्कृते अस्ति। भवन्तः जानन्तु, एवं 300 CE तः 3000 तः आरभ्य 3000 BCE तः आरभ्य 1800 CE पर्यन्तं ये ग्रन्थाः जाताः, टेक्निकल् लिटरेचर्, सैन्टिफिक् लिटरेचर्, अनन्तरं तादृश अनेक विषयाः, ज्ञानस्य भण्डारः समुद्रमिव तदस्ति अस्ति। एतदेव अग्रे अस्माभिः रीइण्टर्प्रेट् करणीयं, पुनर्वाचनं करणीयम्, अनन्तरं पुनः समाजे तस्य प्रसारः करणीयः, विश्वस्य पुरतः स्थापनीयम् इति किं वदामः, किं तस्य वदामः, रिसीव्ड् नालेड्ज् इति अस्ति, प्राप्तज्ञानं। भवन्तः जानन्तु, अस्माकं पूर्विकाः एतावतां ग्रन्थानां रचनां कृत्वा स्थापितवन्तः, रिसीव्ड् नालेड्ज् इति। तद् रिसीव्ड् नालेड्ज् वयम् एतां भाषां वयं न जानीमः, तर्हि कथं प्राप्तुं शक्नुमः? भारतीयज्ञानपरम्परा, इण्डियन् नालेड्ज् सिस्टम् इति अस्ति। तद् विश्वगुरुत्वं प्रति अस्मान् नयति। सो एतद् अनिवार्यमस्ति। इदानीम् अयं कालः संस्कृतस्य अनिवार्यतायाः कालः। संस्कृतभाषा, संस्कृत अध्ययनम् इति तदर्थम् अस्मान् नयति, भारतस्य विश्वगुरुत्वसम्पादनाय, अस्माकं संस्कृतरक्षणाय, ऐडेण्टिटि निमित्तं, कल्चर् रक्षणाय। ऐडेण्टिटि अहं उक्तवान्, परिचयः, अस्माकं परिचयः संस्कृतपरिचयः एव भवति खलु अग्रे। अस्माकं संस्कृतिः तु संस्कृतिरेव भवति, अस्माकं प्राप्तज्ञानं भवति। तत् नालेड्ज् इकानमी मध्ये तस्य किं भवति? तत्र इकनामिक् वाल्यू। एतदेक संस्कृत आधारित 4 डायमेन्शन्स् इति अहं पश्यामि। ऐडेण्टिटि, कल्चर्, सो फस्ट् वन् इस् ऐडेण्टिटि, परिचयः, कल्चर् संस्कृति, रिसीव्ड् नालेड्ज् प्राप्तज्ञानं, तस्य इकनामिक् वाल्यू, आर्थिकपरिवर्तनं। सो एतत् सर्वं संस्कृतद्वारा एव भवति। सो अग्रिमपीढी, अग्रिमपरम्परा एतत् जानीयुः। तदर्थमेव अस्माकं श्रमः भवति, तदर्थमेव अस्माकं कार्यं भवति। सो एतद् अनिवार्यम् इदानीन्तनकाले। एतावत्पर्यन्तमिव न, अग्रिमकालः भारतं तु विकसति इदानीं। भारतस्य अत्यन्त GDP वर्धनमस्ति, सर्वत्र विश्वं भारतं पश्यति, तर्हि इतोपि अस्माभिः ध्येयमस्ति। तदर्थं तु सर्वैः संस्कृतं पठितव्यं भवति, सर्वैः संस्कृतं पठितुम् अवसरः भवेत्, तदर्थं जनाः आकृष्टाः भवेयुः। अत्र तस्य अस्माकम् एकः श्रमः एषः, संस्कृतभारत्याः श्रमः इति एकः महत्त्वपूर्णः श्रमः एतत्। सो मम विषयः एवमस्ति, अहं भवतां भाषायाः सरलतां दर्शितवान्,
भवता पुरतः एतत् साध्यमिति दर्शितवान्। अनन्तरम् अहम् एतस्य अनिवार्यतायाः विषये अपि भवता पुरतः उक्तवान्। अवशिष्टं तु अस्माकं हस्ते अस्ति, यत् करणीयमिति भवतां निर्णयः, अस्माकं निर्णयः। कारणम् एतत् सत्यम् अस्माकं पुरतः विद्यते। अत्र आक्षेपः, विमर्शः, विप्रतिपत्तिः न। एतद् अस्माकम् अग्रे नेतव्यम् इति अस्ति। एतद् दायित्वम् अस्माभिः स्वीकर्तव्यमस्ति। इदानीं बहुभ्यः वर्षेभ्यः अस्माकं ज्येष्ठाः स्वजीवनम् एतस्य कृते समर्पणं कृत्वा कृतवन्तः। एतदेव कार्यम्। इदानीम् अग्रे अस्माकम् अग्रे गमनाय इदानीं यदा वयं यानं चालयामः, यदा भवन्तः ड्रैविङ्ग् जानन्ति, इदानीं तदपि उदाहरणं किञ्चित् कालानन्तरं वक्तुं न शक्नुमः। गियर् चेञ्ज् इति इदानीं वक्तुं न शक्नुमः, कारणं गियर् एव नास्ति, आटो गियर् अभवत्। परन्तु पुरातनयानानि गियर् यानानि भवन्ति। सो दिस् इस् द टैम् टु चेञ्ज् द गियर्। एतत्तु इदानीं फस्ट्तः सेकेण्ड्, सेकेण्ड्तः तर्ड् इदानीं गियर् चेञ्ज् करणीयमस्ति अस्माभिः। कारणम् एतद् अस्माकं स्वाभिमानेन साभिमानम् एतद् अग्रे नेतव्यमस्ति। एतद् अस्माकं दायित्वम् अस्ति।